अथ रुद्रीपाठः। अथ षडङ्गन्यासः। हरिः ॐ मनोजोतृजुखतामाजस्य बृहस्पतिर्यज्ञमिमं तनोत्वरिष्टं यज्ञगुं समिमं दधातु विश्वे देवासैहमादयन्तामों प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अबोध्यग्निः शमिदा जनानां प्रतिधेनुमिवायति मुखासम् जह्वा इव प्रवयामुज्जिहानाः प्रभानवः सिस्रते नाकमच्छ। ॐ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृतया जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्न पात्रं जनयन्त देवाः। ॐ शिखायै वसठ। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु। ॐ कवचाय हुम। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतश्पात् सम्बाहुभ्यान्धमति सम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय बौषठ। ॐ मानस्तोकेतनये मान आयुखिमानो गोकुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीरः विखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट् ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं श्रीशाम्ब सदाशिवाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिः ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः संयन्तु त्वा सस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथियो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु। जेन कर्माण्यपशो मनीखिणो यज्ञे कृण्वन्ति विदथे खुधीराः यदपूर्वं यक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं जेन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। जस्मिन् ऋचः सामजजोगुंकि जस्मिन् प्रतिष्ठिता रथना भाविबाराः जस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वानिव जन्मनुख्याने नीयते भीशुभ्रवार्जिन इव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात् सभूमिगुं सर्वतस्पृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्ये नातिरोहति एतावानस्य महिमातो ज्यायास्य पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोष्येहा भवत्पुनः ततो बिख्वं व्यक्रामस्सा सनानसने अभि ततो विराड जायत विराजो अधिपूरुखः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रकदाज्यं पशुंस्तांसक्रे वायव्यानारण्याग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे
यत्पुरुखं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जदज्ञन्तन्वानान् अवध्नन् पुरुखं पशुं जदनेन जदनेमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां बहुरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरिः ॐ आसुः सिसानो प्रकभो न भीमो घनाघनः क्षोभणस्य रेखणीनाम संक्रन्दनो निमिख एकवीरः शतगुं सेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिखेण जिष्णुना युत्कारेण दुश्चवनेन धिष्णुना तदिन्द्रेण जयत तसहध्वं युधो न रैख्वस्तेन विष्णा सैख्वस्तैः सनिखङ्गिभ्रिवसी सगुंसृष्टा सयुध इन्द्रो गणेन्न सगुंसृष्टजित्सोमपाबाहु सर्दुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयार्थेन रक्ष्यो हामित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमिणो युधा चैर्नस्माकमेत्य वितारथानां बलविज्ञायस्थविरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठगोवित गोत्रभिदङ्गो विदम्बद्रबाहुञ्जयन्तमज्ञप्रमणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुंरभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुश्यवनः प्रतनाखाड्डयुध्योऽश्माकगुं सेना आवतु प्रियोत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाजज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्दग्रह्म महामनसां भुवनच्यवानां घोखो देवानां जयतामुदस्थात् उद्धरेखयमघवन्नायुधानुसत्तुनां मामकानां मना गुंसि उद्वृत्तहन्वाजिनान्वाजिनान्युद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते खुद्दजे स्वस्माकं जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेवा अवताहवेखु अमीखान् चित्तं प्रतिलोभयन्ति ग्रहाणां ज्ञानप्ये परेहि अभिप्रेहि निर्दह हर्षुशोके रन्धेना मित्रास्तमसा सतन्ताम् अवसृष्टा परापत सर्वे ब्रह्मसगुंसिते गच्छान् मित्रान् प्रवृद्धसुमामीखा कञ्चनोचिकः प्रेता जयतान् इन्द्रो वः सर्मजच्छतु उग्रावः सन्तु बाहवो नादृश्या यथा सत असौजासेनामरुतः परेषामभ्येतिन ओजसा स्पर्धमाना ताङ्गू हततमसा बव्रतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराविशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः सर्मजच्छतु विश्वाः सर्मजच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु हरिः ॐ बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्ददज्ञपता बबिहृतं वातजूतो जो अभिरक्षतित्मना प्रजाः पुपोखपुरुधा विराजति उद्युत्तञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकक्षाभुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देभ्यावद्वर्जु आगतगुंरथेन सूर्यत्वचा मध्वाजज्ञगुं समञ्जाथे तं प्रज्ञथा यम्बेनश्चित्रं देवानां तं प्रज्ञथा पूर्वथा विश्वथेमथा ज्येष्ठदातिम्बरिः खदगुं स्वर्विदम् प्रतीचीनं व्रजनन्दोहसे धुनिमासुञ्जयन्तमनुयाः सुवर्धसे अयम्बेनश्चोदयत्विष्णिगर्भात् ज्योतिर्जरायुरजसो विमाने
इममपागुं संगमे सूर्यस्य सुषुन्विप्रामतिभिर्हन्ति चित्रं देवानामुद्गाद्दनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अंतरिक्षगुं सूर्य आत्मा जगतस्तस्तुखश्च आन इडाभिर्विदथे कुसुसस्ति विश्वानरः सविता देव एतु अपि जथाजुवानो मत्सथानो विश्वं जगदभिविद्वे मनीखा जददकच्चवृत्रहन्नुदगा अविसूर्य सर्वन्तदिन्द्रतेवसे तरणुसदरिसतो ज्योतिष्कृतसि सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं संजभार यद्येदयुक्तहरितः सदस्तादाद्रात्रिवासस्तनुतैषिमस्मै तन्मित्रस्य वरुणस्याविचक्षे सूर्यो रूपं कृणुतेद्योरुपस्थे अनन्तमन्यदृशदशपाजः कृष्णमन्यद्धरितः संभरन्ति बणमहा असि सूर्यबडादित्यमहा असि महस्ते सतो महिमापनस्य ते धादेव महा असि बट सूर्य सर्वसा महा असि सत्रादेव महा असि मनः देवानां सूर्यः पुरोहितो विज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम् अधिया देवा उदिता सूर्यस्य निर्गुंहसः विवृता निर्वद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धु पृथिवी उतद्यौहौ आकृष्णेन रजसा वर्तमानो निवेशयन्मृतन्मृतञ्च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् हरिः ॐ ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमयाग्रिसन्ताभिचाकसीः जामिकुङ्गिरिसन्तहस्ते विभर्सस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसीः पुरुखं जगत शिवेन वचसा त्वाग्रिसाक्षा बदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जं भयस्सर्वाश्जातु धान्योद्धराचिः परासुव असौ जस्ताम्रो अरुण उत वप्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसो वैखागुं हेड ईमहे असौ जो वत्सर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौ जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम जास्सते हस्त इखवः पराता भगवो वप विज्यन्धनुः कपर्दिनो विसल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गदिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौज इखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निसीर्य सल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो बधीः पितरं मोदमातरं मानः प्रियास्तन्नो रुद्ररिरिकः मानस्तोकेतन ये मान आयुखिमानो गोकुमानो अश्वेखुरीरिकः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्वकीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुसाय व्याधिने नानां पतये नमो नमो भवष्यहेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवष्कृतायोखधीनां पतये नमो नमो मन्त्रिणे वार्याय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नायतया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इकुदिमते तस्कराणां पतये नमो नमः स्त्रिकाभ्यो जिघागुंसद्भ्यो मुसृणतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो षद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धाद्भ्यश्च वो नमो नमः
सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आभ्याधिनीभ्यो विदन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीत्रिभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः करमारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयोभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च स्थिकण्ठाय च नमः कपर्दिने च उत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीडुष्टमाय च खुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्हीयसे च नमो वृद्ध्याय च सवृधे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगलिभ्याय च नमो जघन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिसर्वाय च नमः आसुकेणाय चासुरथाय च नमः सूराय चाबभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दोन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे च खुदिमते च नमस्तीक्ष्णे सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय चावट्याय च नमो विघ्र्याय चातप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय चावर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सस्फ्याय च फेन्याय च नमः सिकत्याय च प्रभाजाय च नमः किगुंसिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रवथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेख्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुष्क्याय च हृत्याय च नमः पागुंसभ्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरुमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमः इगुकिद्भ्यो धनुष्किद्भ्यश्च वो नमो नमो वह किरिकेभ्यो देवानांगुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अंधसस्पदे दरिद्र नीललोहित आसां प्रजानां मेषां पशूनामाभेर्माङ्रोन्मोचनः किञ्चनाममत इमा रुद्राय तवशे कपर्दिने क्षयद्वीराय प्रभ्रामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवातनोः शिवा विश्वाहा भेखजी शिवारुतस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हेतिर्मृणुक्तुपरितेकस्य दुर्मतिर्घायोः अवस्थिरामगवद्वस्तनुखवीडवस्तोकायतन याय मृड मे दुष्टमशिवतम शिवो नः शुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वशान आचर पिनाकं विप्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो न्यमस्मिन्योपन्तुताः सहस्राणि सहस्रो बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जे रुद्रादिभूम्यां तेखागुं सहस्रजोजने बधन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि तेखागुं सहस्रजोजने बधन्वानि तन्मसि नीलग्रीवाः स्तिकण्ठा दिवगुं रुद्रा उपस्थिताः तेखागुं सहस्रजोजने वधन्वानि तन्मसि नीलग्रीवाः स्तिकण्ठाः सर्वा अधः क्षमाचराः तेखागुं सहस्रजोजने वधन्वानि तन्मसि
जे वृक्षे कुशस्पिञ्जरा नीलग्रीवा विलोहिताः ते खागुं सहस्रजोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते खागुं सहस्रजोजने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृधा आयुर्युधः ते खागुं सहस्रजोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गिणः ते खागुं सहस्रजोजने वधन्वानि तन्मसि जेन्नेखु विदन्ति पात्रे खूपितो जनान्न ते खागुं सहस्रजोजने वधन्वानि तन्मसि ज एतावन्तस्य भूयागुंसस्य दिशो रुद्रावितस्थिरे ते खागुं सहस्रजोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखाम्बरखिमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तनो देष्टितमे खाञ्जम्बे ददमः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जे खां वातैखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तनो देष्टितमे खाञ्जम्बे ददमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्नमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तनो देष्टितमे खाञ्जम्बे दधमः ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ वयगुं सोमव्रते तव वनस्तनोखुवृतः प्रजावन्तः सचेमहि ऐखते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वा ऐखते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमहजवदेव त्र्यम्बकम् यथानुवसससिरदथानः श्रेयसस्कृत्यथानो व्यवसाययात् भेखजमसि भेखजङ्गवे स्वायपुरुखाय भेखजम् सुखं मेघाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूज्वतोतिः अवतत धन्वापिनाकावशः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखञ्जमदग्नेः कश्यपश्य त्रायुखम् यद्देवे कुत्र्यायुखं तन्नो अस्तु त्रायुखम् शिवो नामाशिस्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखे नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ उग्रस्य भीमस्य ध्वान्तस्य धुनिश्च सास उमाश्चाभ्युगवाच विक्षिपः स्वाहा अग्निगुं हृदयेनासनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जकना सर्वमतश्नाभ्यामीशानमन्युना महादेवमन्तः परिशब्देनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंगीनिकोश्याभ्याम् उग्रं लोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं पक्रीडेन मरुतो बलेन शाद्यान् प्रमुदा भवस्य कण्ठ्यगुं दृश्यान्तः पार्श्व्यमहादेवस्य जत्कित्सर्वस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुंशेभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोत्याशाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्तै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथ्वीभ्यां स्वाहा हरिः ॐ वाजश्च मे प्रशवश्च मे प्रियतिश्च मे प्रशितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रुवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जदनेन कल्पन्ताम् प्राणश्च मे पानश्च मे प्यानश्च मे शुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जदनेन कल्पन्ताम् ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे सर्म च मे वर्म च मे अङ्गानि च मे स्थीनि च मे परोगुंखि च मे शरीराणि च मे आयुश्च मे जरा च मे ददनेन कल्पन्ताम् ज्येष्ठञ्च मे आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे परिमा च मे प्रतिमा च मे बर्हिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जदनेन कल्पन्ताम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिख्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे जदनेन कल्पन्ताम् ऋत
अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्तं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे जदनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मे जदनेन कल्पन्ताम् संच मे मयश्च मे प्रियंच मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च मे जदनेन कल्पन्ताम् ऊर्क च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधुश्च मे सग्दिश्च मे सपीतिश्च मे कृष्टिश्च मे वृषिश्च मे जैत्रं च मे औद्भिद्यं च मे जदनेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चितं च मे नं च मे छुच्च मे जदनेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च मृद्धं च मृद्धिश्च मे कृप्तं च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुदगाश्च मे खलवाश्च मे प्रियङ्गवश्च वेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रपु च मे जदनेन कल्पन्ताम् अग्निश्च मे आपश्च मे वीरुधश्च मे औषधयश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशुव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जदनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे रथश्च मे एमश्च मे इतिया च मे गतिश्च मे जदनेन कल्पन्ताम् अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूखा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम् पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समा च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जदनेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे ताभ्यश्च मे धिपतिश्च मे उपागुंसुश्च मे अन्तर्जामश्च मे ऐन्द्रवायवश्च मे मैत्रा वरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्ताम् आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्पतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाक्नीवतश्च मे हार्योजनश्च मे जदनेन कल्पन्ताम् सुर्चश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवणे च मे पूतभृच्च मे आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभृतश्च मे श्वगाकारश्च मे जदनेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथ्वी च मे दितिश्च मे द्यौश्च मे गुलयः सक्करयो दिशश्च मे जदनेन कल्पन्ताम् वृतं च मे ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्टीपे बृहद्रथन्तरे च मे जदनेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रियस्त्रिंशश्च मे जदनेन कल्पन्ताम् चतस्रश्च मे टौश्च मे द्वादश च मे घोटश्च मे विगुंसतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे खत्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे जदनेन कल्पन्ताम् त्र्यविश्च मे द्वितीयवाच्च मे द्वितीयोहि च मे पंचावी च मे त्रिवत्साश्च मे तुर्जवाच्च मे तुर्जोहि च मे जदनेन कल्पन्ताम् पष्टवाच्च मे
सौही च मोक्षा च मे वसा च मरिखभश्च मे बेहश्च मे नड्वाश्च मे धेनुश्च मे जदनेन कल्पन्ताम् वाजाय स्वाहा प्रशवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वशवे स्वाहा हरपतये स्वाहा हे मुग्धाय स्वाहा मुग्धाय वेनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहा आन्त्याय भवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राणमित्रा यजन्ता सजमन ऊर्जे त्वा वृष्टे त्वां प्रजानां त्वाधिपत्याय आयुर्जज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां पुंस्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनो यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां गुंस्वर्यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेत् स्वाहा हरिः ॐ ऋचं वाचं प्रपद्ये मनो जजुः प्रपद्ये शाम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्रया भुवदूती सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रवन्दसे बृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे शञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिकृतदेवः पर्जन्यो अभिवरेखतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारात हव्या सन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमा सुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथिविनो भवानिक्षरान्निवेशनि यच्छानः सर्वसप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातनः महेरणाय चक्षसे यो वः शिवतमो रसस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोजस्य छयाय जिन्वथ आपो जन जथाचनः द्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुं हमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृते द्रिगुं हमा जोक्ते सन्दृशिजीव्या संजोक्ते सन्दृशिजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप औषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम सरदः सतं जीवेम सरदः सतगुं शृणुयाम सरदः सतं पब्रवाम सरदः सतमदीनाः श्याम सरदः सतं भूयश्च सरदः सतात्त हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्
गायत्री त्रिष्टुब्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिः ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः संयन्तु त्वा सस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथियो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे खुधीराः यदपूर्वं यक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं जेन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु जस्मिन् ऋचः सामजजो गुंकि जस्मिन् प्रतिष्ठिता रथना भाविबाराः जस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरसवानिव जन्मनुख्याने नीयते भीसुभ्रवार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रसेरेखा पुरुषः सहस्राक्षः सहस्रपात् सभूमिगुं सर्वतस्पृत्वात् अतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्ये नातिरोहति एतावानस्य महिमातो ज्यायास्य पुरुषः पादोश्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोश्येहा भवत्पुनः ततो बिख्वं व्यक्रामस्सा सनानसने अभि ततो विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मादज्ञा सर्वहुतः संभृतं प्रकदाज्यम् पशुंस्तांसक्रे वायव्यानारण्याग्राम्याश्च ये तस्मादज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च ये यत्पुरुखं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहू किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशीष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जदज्ञन्तन्वानान् अबध्नन् पुरुखं पशुं जदनेन जदनेमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां बहुरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरिः ॐ आसुः सिसानो प्रखभो न भीमो घनाघनः क्षोभणस्य रेखणीनां संक्रन्दनो निमिष एकवीरः शतगुं सेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिषेण जिष्णुना युत्कारेण दुश्चवनेन धिष्णुना तदिन्द्रेण जयतत सहध्वं युधो न रैख्वस्तेन विष्णा सैख्वस्तैः सनिखङ्गिभ्रिवसी सगुं सृष्टा सयुध इन्द्रो गणेन
सगुंसिष्टजित्सोमपाबाहु सर्दुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयार्थेन रक्ष्यो हा मित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमिडो युधा चैर्नस्माकमेत्य वितारथानाम् बलविज्ञायस्थविरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठगोवित गोत्रभिदङ्गो विदम्बद्रबाहुञ्जयन्तमज्ञप्रमणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुंरबध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः सतमन्युरिन्द्रः दुष्यवनः प्रतनाखाड्डयुध्योऽश्माकगुं सेना आवतु प्रियोत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाजज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्दग्रह्म महामनशाम्भुवनच्यवानां घोखो देवानां जयतामुदस्थात् उद्धरेखयमघवन्नायुधान्युत्सत्तूनां मामकानां मना गुंसि उद्वृत्तहन्वाजिनान्वाजिनान्युद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते खुद्दजे स्वस्माकं जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति ग्रहाणां ज्ञानप्ये परेहि अभिप्रेहि निर्दह हर्षशोके रन्धेना मित्रास्तमसा सजन्ताम् अवसृष्टा परापत सरभ्ये ब्रह्मसगुंसिते गच्छान् मित्रान् प्रवृद्धसुमामीखा कञ्चनोचिकः प्रेता जयतान् इन्द्रो वः सर्मजच्छतु उग्रावः सन्तु बाहवो नादृश्या यथा सत असौजासेनामरुतः परेषामभ्येतिन ओजसा स्पर्धमाना ताङ्गू हततमसा बव्रतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः सर्मजच्छतु विश्वाहा सर्मजच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु हरिः ओम बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्ददज्ञपता बभिहृतम् वातजूतोजो अभिरक्षतित्मना प्रजाः पुपोखपुरुधा विराजति उद्युत्तञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् जेनापावकक्षशाभुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देभ्यावद्वर्जु आगतगुंरथेन सूर्यत्वचा मध्वाजज्ञगुं समञ्जाथे तं प्रज्ञथा यम्बेनश्चित्रं देवानां तं प्रज्ञथा पूर्वथा विश्वथेमथा ज्येष्ठदातिम्बरिः खदगुं स्वर्विदम् प्रतीचीनं व्रजनन्दोहसे धुनिमासुञ्जयन्तमनुयाः सुवर्धसे अयम्बेनश्चोदयत्पुष्णिगर्भात् ज्योतिर्जरायुरजसो विमाने इममपागुं संगमे सूर्यस्य सुषुन्विप्रामतिभिर्हन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अंतरिक्षगुं सूर्य आत्मा जगतस्तस्तुखश्च आन इडाभिर्विदथे कुसुसस्ति विश्वानरः सविता देव एतु अपि यथाजुवानो मत्सथानो विश्वं जगदभिवित्वे मनीखा जददकच्चवृत्रहन्नुदगा अविसूर्य सर्वन्तदिन्द्रदेवसे तरणुसदरसतो ज्योतिष्कृतसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं संजभार यद्येदयुक्तहरितः सदस्तादाद्रात्रिवासस्तनुतेषिमस्मै तन्मित्रस्य वरुणस्याविचक्षे सूर्यो रूपं कृणुतेद्योरुपस्थे अनन्तमन्यदृशदशपाजः कृष्णमन्यद्धरितः संभरन्ति बणमहा असि सूर्यबडादित्यमहा असि महस्ते सतो महिमापनस्यते धादेव महा असि बट सूर्य सर्वसा महा असि सत्रादेव महा असि मनः देवानाम सूर्यः पुरोहितो विज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम् अधिया देवा उदिता सूर्यस्य निर्गुंहसः विवृता निर्वद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धु पृथिवी उतद्यौहौ आकृष्णेन रजसा वर्तमानो निवेशयन्मृतन्मृतञ्च हिरण्येन सविता रथेन देवो जातिभुवनानि पश्यन् हरिः ओम ओम भूः ओम भुवः ओम स्वः ओम नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिकुं गिरिसन्तहस्ते विभर्सस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसीः पुरुखं जगत शिवेन वचसा त्वाग्गिरिसाक्षा बदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत
अद्यवोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जं भयस्सर्वाश्जातु धान्योद्धराची हि परासुव असौ जस्ताम्रो अरुण उत वप्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसो वैखा गुं हेड ईमहे असौ जो वत्सर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम्म जास्सते हस्त इखवः पराता भगवो वप विज्जन्धनुः कपर्दिनो विसल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गदिः जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौज इखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निसीर्य सल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो बधीः पितरं मोदमातरं मानः प्रियास्तन्नो रुद्ररिरिखः मानस्तोकेतन ये मान आयुखिमानो गोकुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जरायत्वकीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुसाय व्याधिने नानां पतये नमो नमो भवष्यहेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्यै वनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवष्कतायोखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाया क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नायतया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इकुदिमते तस्कराणां पतये नमो नमः श्रिकायभ्यो जिघागुंसद्भ्यो मुसृणतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो शद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धाद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आभ्याधिनीभ्यो विदन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः करमारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयोभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च स्थिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीदुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्खीयसे च नमो वृद्ध्याय च सवृधे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगलिभ्याय च नमो जघन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिसर्वाय च नमः आसुकेणाय चासुरथाय च नमः सूराय चाबभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दोन्दुभ्याय च हनन्याय च नमो
धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुदिमते च नमस्तीक्ष्णे सवे चायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो विघ्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सस्फ्याय च फेन्याय च नमः सिकत्याय च प्रभाजाय च नमः किगुंसिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रवथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेख्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुष्क्याय च हृत्याय च नमः पागुंसभ्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरुमाणाय च अभिघ्नते च नमः आखिदते च प्रखिदते च नमः इगुकिद्भ्यो धनुष्किद्भ्यश्च वो नमो नमो वह किरिकेभ्यो देवानांगुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अंधसस्पदे दरिद्र नीललोहित आसां प्रजानां मेषां पशूनामाभेर्माङ्गरोन्मोचनः किञ्चनाममत इमा रुद्राय तवशे कपर्दिने क्षयद्वीराय प्रभ्रामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनोः शिवा विश्वाः भेखजी शिवारुतस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हेतिर्मृणुक्तुपरितेकस्य दुर्मतिर्घायोः अवस्थिरामगवद्वस्तनुखवीडवस्तोकायतन याय मृड मे दुष्टमशिवतम शिवो नः शुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वशान आचर पिनाकं विप्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो न्यमस्मिन्युपन्तुताः सहस्राणि सहस्रो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि असंख्याता सहस्राणि जे रुद्रादिभूम्याम् तेखागुं सहस्रजोजने बधन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि तेखागुं सहस्रजोजने बधन्वानि तन्मसि नीलग्रीवाः स्तिकण्ठा दिवगुं रुद्रा उपसृताः तेखागुं सहस्रजोजने वधन्वानि तन्मसि नीलग्रीवाः स्तिकण्ठाः सर्वा अधः क्षमाचराः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे वृक्षे कुशस्पिञ्जरा नीलग्रीवा विलोहिताः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृधा आयुर्युधः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गिणः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जेन्नेखु विदन्ति पात्रेखु पिबतो जनान्न तेखागुं सहस्रजोजने वधन्वानि तन्मसि ज एतावन्तस्य भूयागुंसस्य दिशो रुद्रावितस्थिरे तेखागुं सहस्रजोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखाम्बरखिमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्द्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तनो द्वेष्टितमेखान्यम्बे ददमः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जेखाम्बातेखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्द्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तनो द्वेष्टितमेखान्यम्बे ददमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्द्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिखमोजस्तनो द्वेष्टितमेखान्यम्बे ददमः ओम स्वः ओम भुवः ओम भूः।